ध्येयं सदा परिभवघ्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं धृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम् वन्दे महापुरुषते चरणारविन्दम्। श्रीमद्भागवतस्य दशमस्कन्धस्य सप्ताशीतितमः अध्यायः वेदस्तुति नाम्ना ज्ञायते। अस्य अध्यायस्य षोडशः यः श्लोकः। श्रुतिकृतस्तुति दृष्ट्या तृतीयः यः श्लोकः तस्य पदानां पदार्थानां च विषये चर्चा समजनी। श्लोकः अस्ति इति तव सूरयः त्र्यधिपते खिललोकमल क्षपणकथामृताब्धिम् अवगाह्य तपांसि जहुः किमुत पुनः स्वधाम विधुताशयकालगुणाः परम भजन्ति ये पदमजस्र सुखानुभवम्। अत्र वाक्यद्वयं वर्तते। अस्य पद्यस्य पूर्वार्धे एकम वाक्यम उत्तरार्धे च अपरम वाक्यम। तत्र पूर्वार्धे क्रियापदं वर्तते जहुः। त्यक्तवन्तः ऊहात्यागे इति धातुः तस्य लिट्लकारस्य प्रथमपुरुषस्य बहुवचनं रूपं जहुः। त्यक्तवन्तः परिहृतवन्तः मुक्तवन्तः किल मुमुचुः परिजहरुः इत्यादि शब्दः पर्याय रूपेण अत्र प्रयोक्तुं शक्यते। जहुः त्यक्तवन्तः। अत्र प्रश्नः भवति के जहरुः के जहुः काः जहुः कानि च जहुः। अत्र कर्तृविषये प्रश्नः क्रियते। तर्हि कर्तृपदम् अत्र वर्तते सूरयः। सूरयः विवेकिनः विद्वांसः विपश्चितः सुधियः जहरुः जहुः। विद्वांसः जहुः त्यक्तवन्तः। अत्र संबुद्धि पदं वर्तते त्र्यधिपते। श्रुतयः भगवन्तं संबोधनेन स्वाभिमुखं कुर्वन्ति। हे त्र्यधिपते हे त्रयाणां गुणानां अधिपते हे मायापते
हे माया स्वामिन् सूरयः जहुः। किं जहुः? तर्हि प्रश्नः कर्मणः वर्तते। तपांसि जहुः। तपन्ति संतापयन्ति पीडयन्ति इति तपांसि दुःखानि। तानि दुःखानि विद्वांसः त्यक्तवन्तः। दुःखैः मुक्ताः जाताः। दुःखं त्रिविधं स्वीक्रियते। यः कश्चिदपि अस्मिन् संसारे अस्ति स त्रिविधेन दुःखेन पीडितः वर्तते। त्रीणि दुःखानि जीवात्मानं तपन्ति संतापयन्ति। तानि दुःखानि सन्ति आध्यात्मिकानि आधिदैविकानि आधिभौतिकानि च। आध्यात्मिकं यत् दुःखं तदपि द्विधा भवति। शारीरं मानसं च। यद् दुःखं शरीरे भवति अर्थात दुःखस्य कारणं यदि शरीरं भवति, यथा शरीरे ज्वरः भवति, केनचित् शस्त्रेण आघातः भवति, व्रणः भवति, शरीरे विद्यमानः यः व्रणः आघातः ज्वरादि रोगः तद्वशात् आत्मनि यद् दुःखं भवति तद् दुःखं शारीरम् उच्यते। शरीरम् अधिकृत्य एतद् भवति। दुःखस्य कारणं शरीरनिष्ठम्। अपरं मानसं दुःखं भवति। मनसि अंतःकरणे आधिः भवति, चिंता भवति, रागः भवति, द्वेषः भवति कञ्चित् प्रति। तस्मात् कारणात् मनः अधिकृत्य यत् दुःखं तद् मानसम् उच्यते। एवं मानसं शारीरं च दुःखम् आध्यात्मिकम् उच्यते। आत्मानम् अधिकृत्य एतद् दुःखं भवति। अत्र आत्मशब्देन शरीरं मनः अंतःकरणं वा ग्राह्यं। तो आत्मानम् अधिकृत्य शरीरं मानसं च अधिकृत्य जायमानं दुःखं
आध्यात्मिकं यद् दुःखं देवेभ्यः उत्थितं भवति देवान् अधिकृत्य भवति तद् दुःखं यस्य दुःखस्य कारणं देवाः भवन्ति इंद्रस्य प्रकोपेन अधिक वृष्ट्या अनावृष्ट्या भूकंपादिना पृथिव्यादिना परमाण्वस्त्र प्रयोगादिना यत् जायमानम् आत्मनि दुःखं तत् आधिदैविकम् उच्यते। देव शब्देन वेदे तत्वानि अपि व्यपदिष्टानि यथा पृथ्वी देवता चंद्रमा देवता सूर्यः देवता इत्यादि उक्तं वर्तते। एवं तत्वानि तत्वाधिष्ठात्रीः देवताः च अधिकृत्य जायमानं दुःखम् आधिदैविकम् उच्यते। तृतीयं दुःखं भवति आधिभौतिकम्। भूत शब्देन अत्र प्राणिनः गृह्यन्ते। प्राणिभ्यः जायमानं दुःखं यस्य दुःखस्य कारणानि भूतानि भवन्ति प्राणिनः भवन्ति। यथा व्याघ्रात् दस्युभ्यः शत्रुभ्यः जायमानं यद् दुःखं भूतानि अधिकृत्य प्राणिनः अधिकृत्य जायमानं दुःखम् आधिभौतिकम् उच्यते। एवं त्रिविधानि दुःखानि सन्ति। एषां त्रिविधानां दुःखानाम् अत्यन्ताभावः आत्यंतिकी निवृत्तिः एव योग दर्शने सांख्ये न्याये च मोक्ष शब्देन अपवर्ग शब्देन ऐसा दुःख निवृत्तिः अभिहिता। अत्र तपांसि इति शब्देन सामान्यतः एतानि त्रिविधानि दुःखानि विवक्षितानि सन्ति। तो हे त्र्यधिपते अखिल त्र्यधिपते सूरयः तपांसि जहुः। एतानि दुःखानि त्यक्तवन्तः। पुनः प्रश्नः भवति किं कृत्वा कस्मात् कारणात् तपांसि जहुः। तर्हि वदति अवगाह्य। अव उपसर्गः गाहु विलोडने धातुः। तर्हि लेप प्रत्ययः अवगाह्य अवगाहनं कृत्वा आकण्ठम् आशिरः वा निमज्जनं कृत्वा स्नात्वा सम्यक् रूपेण
श्रुत्वा श्रवणेन्द्रियेण अवगाहनं कृत्वा किम अवगाह्य तर्हि यत्र लेबन्तस्य अवगाहन क्रियायाः कर्मणः विषये प्रश्नः विधीयते। किम अवगाह्य कस्य अवगाहनं कृत्वा कुत्र निमज्जनं कृत्वा कुत्रात्यन्तस्नानं विधाय सूरयः तपांसि दुःखानि त्यक्तवन्तः इति प्रश्नः तत्रोत्तरम् अनेन समस्तेन पदेन दीयते। अखिल लोकमलक छपन कथा मृताब्धिम इति अखिल इत्यतः आरभ्य एतावत् यात् पर्यन्तं कर्मपदं वर्तते। अब्धिम अवगाह्य समुद्रम अवगाह्य समुद्रे स्नानं कृत्वा। तर्हि पुनः प्रश्नः, कस्मिन् समुद्रे स्नानं कृत्वा कं समुद्रम अवगाह्य? किं क्षार समुद्रम, किं दधि समुद्रम, उत क्षीर समुद्रम अवगाह्य? तर्हि अब्धेः विशेषणत्वेन वर्तते अमृताब्धिम। अमृतस्य समुद्रम अवगाह्य, अमृतस्य सुधायाः यः विराजते सिन्धुः तम अवगाह्य। न लवणस्य न दधनः न इक्षुरसस्य च समुद्रम अवगाह्य अमृतस्य अब्धिम। पुनः प्रश्नः, ते सूरयः अमृत समुद्रम कुत्र लब्धवन्तः? किम असौ अमृताब्धिः कुत्र वर्तते? कीदृशः स वर्तते? यस्मिन् अवगाहनं कृत्वा ते त्रिविधैः दुःखैः अत्यन्तं मुक्ताः जाताः। तर्हि अमृतस्य विशेषणं वर्तते कथामृतम्। कथा एव अमृतम्, कथा एव अमृतं वर्तते। तस्य अब्धिं समुद्रम कथारूपम यत् वर्तते अमृतं तस्य अब्धिं सिन्धुम अवगाह्य त्रिविध दुःखैः मुक्ताः जाताः। अत्र भगवतः कथा वर्तते उपमेया उपमानभूता च वर्तते सुधा अमृतम्। अत्र मयूरव्यंजकादि समासः। तत्र मयूरव्यंजकादि समासे उत्तर पदार्थस्य प्रधानता भवति।
उपमित समासः एकः भवति तत्र पूर्वपदार्थस्य प्रधानता भवति। तत्र पाणिनेः सूत्रद्वयं वर्तते। उपमितं व्याघ्रादिभिः सामान्या प्रयोगे। यदि साधारण धर्मस्य प्रयोगः न क्रियते, साधारण धर्मवाचकः शब्दः यदि न प्रयुज्यते, तदा उपमितं यद् भवति, उपमेयं भवति, तत् व्याघ्रादिभिः उपमानवाचकैः सुबन्तैः पदैः समस्यते। तो यदि उपमित समासः स्वीक्रियते तर्हि उपमित समासे पूर्व पदार्थस्य प्राधान्यं भवति। यथा व्याघ्र पुरुषः, तब पुरुष इव व्याघ्र इव पुरुषः। व्याघ्र इति विशेषणं जातं, पुरुष इति पूर्व पदार्थः यः वर्तते स प्रधानभूतः विशेष्यभूतः जातः। तथैव यदि यत्र क्रियते कथा अमृतम इव कथामृतम, तदा अर्थः भविष्यति अमृतम इव या कथा वर्तते ताम कथाम अवगाह्य। कथायाः अत्र प्राधान्यं भवति, विशेष्यता भवति। तर्हि अमृत सदृशीं कथाम अवगाह्य इति अर्थः यदि क्रियते तर्हि अयम् अर्थः अत्र समीचीनः नास्ति। यतोहि अवगाहन कर्मत्वं वस्तुतः द्रव पदार्थे भवति। जले अवगाहनं भवति, अमृतम् अपि द्रव पदार्थः। तो अमृतस्य समुद्रे अमृते अवगाहनं कर्तुं शक्यते, किन्तु कथायाम् अवगाहन शब्दस्य यः मुख्यार्थः वर्तते स सम्यक् न संगच्छते। अतः यत्र अवगाहन कर्मत्वम् उपमित समासस्य बाधकं वर्तते। अतः अत्र मयूरव्यंजकादि समासः स्वीकरणीयः। तर्हि भविष्यति कथा रूपं कथा भिन्नम अमृतम। तो अमृते अत्र अवगाहन कर्मत्वं बाधितं नास्ति अमृतस्य द्रवत्वात्। अतः यत्र मयूरव्यंजकादि समासः। एतादृशे स्थले ये साहित्यम् अधीयानाः छात्राः सन्ति तेषां संशयः भवति कः समासः यत्र स्वीकरणीयः। यदि उपमित समासः स्वीक्रियते तर्हि उपमालंकारः, यदि मयूरव्यंजकादि समासः स्वीक्रियते तदा तु अत्र रूपकालंकारः स्वीक्रियते। तत् कः स्वीकरणीयः तत्र निर्णयः वर्तते। अन्यः यः कश्चित् शब्दः वर्तते तस्य अर्थस्य अन्वयः कुत्र संभवति इति पूर्वं विचारणीयम्। अत्र अवगाह्य पदस्य
अवगाहनं पूर्वकालिकम् अवगाहनं यत् वर्तते, पूर्वकालिकस्य अस्य अवगाहनस्य मुख्यरूपेण कर्मत्वं द्रवभूते पदार्थे एव संभवति। अतः अत्र रूपकम् एव स्वीकरणीयम्। उपमित समासः अत्र न स्वीकरणीयः। अतः अत्र कथायाम् अमृतस्य आरोपः वर्तते। अतः रूपकालङ्कारः एतादृशे स्थले स्वीक्रियते। किन्तु अन्यत् यदा कश्चित् वदति वन्दे महापुरुषते चरणारविन्दम, हे महापुरुष तव चरणारविन्दम वन्दे, तो वंदन क्रियायाः अत्र कर्मत्वम् अरविन्दे न संभवति, अपितु चरणे एव संभवति। अतः यत्र उपमित समासः स्वीकरणीयः, उपमालंकारश्च आश्रयनीयः। अतः चरण सदृश अरविंद सदृशं चरणं वन्दे, वंदन क्रियायाः कर्मत्वस्य मुख्य रूपेण चरणे एव संभवात्। अतः अत्र उपमित समासः उपमालंकारः। तो एतादृशे समस्ते पदे द्वयोः समासयोः संशयः भवति। तत्र निर्णायकम् अन्यदेव पदं भवति। अत्र उपमायाः साधकत्वं वर्तते अथवा रूपकस्य इति। यत्र तु कस्यचिदपि साधकत्वं बाधकत्वं च न भवति, तत्र एतादृशे स्थले द्वयोः उपमारूपकयोः सन्देहसंकरः स्वीक्रियते। यथा कश्चित् वदति चरणारविन्दं शोभते, तो शोभन क्रिया कर्तृत्वं चरणेपि संभवति अरविन्देपि च संभवति। अत्र शोभन क्रिया कर्तृत्वं न उपमायाः साधकं न रूपकस्य बाधकं न रूपकस्य साधकं न उपमायाः बाधकं। तस्मात् तत्र द्वयोः अलङ्कारयोः सन्देहसंकरः स्वीकर्तुं शक्यते। तर्हि यत्र कथायाम् अमृतत्वस्य आरोपात् रूपकालङ्कारः वर्तते, तो कथा रूपं यत् वर्तते अमृतं, तस्य अमृतस्य समुद्रम् अवगाह्य कथायाम् अमृतत्वस्य आरोपेण अमृते यत् अमरत्व प्रदान शक्ति या वर्तते, तर्पकत्वं या वर्तते शक्ति, एवं च माधुर्यं सकल जनाह्लादकत्वं दुःख विनाशकत्वं यत् अमृत पदार्थस्य वर्तते, अमृत पदार्थे वर्तते, तत् कथायां द्योत्यते प्रकाश्यते। अतः वस्तुध्वनिः अपि एतादृशे स्थले स्वीकरणीयः। तो कथा रूपस्य अमृतस्य यः समुद्रः, तत्रापि कथामृतस्य समुद्र इति कथनेन समुद्रे यथा गाम्भीर्यं भवति, तथैव कथायां गाम्भीर्यं भवति। कथायाः वस्तुतः रहस्यं भागवतीं कृपां विना अवगन्तुं न शक्यते। यतः कृष्णादीनां तादृशानि चरितानि सन्ति यत्र
सामान्यजनानां कृते पदे पदे संशयः समुदेति। तो कथा अमृताब्धिः वर्तते, अनन्तः अनन्ता वर्तते कथा इति अब्धिपदेन द्योत्यते। तर्हि कथामृताब्धिम् अवगाह्य तर्हि कीदृशी सा कथा वर्तते? तो सा कथा वर्तते क्षपणी, क्षप्यते अनया इति क्षपणी। क्षप प्रेरणे धातुः चुरादिः अस्ति, अतः प्रेरण करणभूता, अपसारण करणभूता, प्रक्षालन कर्मभूता कथा वर्तते। या क्षपण इत्यत्र करणे ल्युट् प्रत्ययः स्वीक्रियते, तर्हि क्षपणस्य विनाशस्य अपसारणस्य करणभूतायस्ति कथा। कस्य क्षपणं कथया क्रियते? तर्हि वर्तते मलस्य अथवा मलानां, रागद्वेषादि रूपाणां मलानां। एते मलाः केषां सन्ति? लोकानां, जनानां, जीवानां। ते के जीवाः? तो अखिलाः जीवाः। तो अखिलानां लोकानां ये मलाः सन्ति, रागद्वेषादयः सन्ति, तेषां क्षपणस्य, अपसारणस्य, विनाशनस्य करणभूता अथवा विनाशिका या वर्तते कथा। तद्रूपं यत् वर्तते अमृतं, तस्य अमृतस्य समुद्रं सामान्यैः अकृतपुण्यैः तत्रापि पापात्मभिः दुरवगाहं कथामृतम् अवगाह्य। अखिल शब्दस्य अन्वयः मलेनापि कर्तुं शक्यते। अखिलाः ये सन्ति लोकानां मलाः, तेषां क्षपण कथा मृताब्धिम् अवगाह्य तपांसि जहुः। तर्हि पुनः प्रश्नः भवति, कस्य कथा अखिल लोकमल क्षपण विनाशन प्रक्षालन हेतुभूता वर्तते? कथयति तव, तव भगवतः एव, न अन्यस्य। यद्यपि अत्र एव शब्दः नास्ति, तथापि सर्वं वाक्यं सावधारणम् इति नियमेन अत्र तवैव भगवतः एव तवैव याः नानाः कथाः सन्ति, अमृत रूपाः याः कथाः सन्ति, कथाः अनन्ताः सन्ति, तत्समुद्रं तत्समुद्रे ये अवगाहनं कुर्वन्ति, अवगाहनं कृतवन्तः ते सूरयः, ते एव विवेकिनः। तपांसि त्रिविधानि दुःखानि जहुः त्यक्तवन्तः। भगवतः कथायाः श्रवणेन त्रिविध दुःख
विनाशः त्रिविध दुःखानां अत्यंता भावः। तो ये सूरयः एवं कुर्वन्ति अमृत मधुराम अमृतादपि एवं वक्तुं शक्यते मधुरतराम मधुरतमाम कथां ये आस्वादयन्ति तेषां कथायां कथामृत जले मृत समुद्रे अवगाहनेन सर्वे मलाः ये सन्ति रागादयः ते प्रक्षालिताः भवन्ति। अतः सतां प्रवृत्तिः तवैव कथायां भवति। सतां प्रवृत्तिः तत्रैव भवति। सूरीणां तत्रापि विदुषां प्रवृत्तिः तत्रैव भवति यत्र वेदानां तात्पर्यं भवति। अस्माकं श्रुतीनां तात्पर्यं त्वयि एव वर्तते। अतएव सूरयः ये विद्वांसः मनीषिणः अपि ये सन्ति ते तव कथाम् अवगाहन्ते अवगाह्य च ततः मुक्ताः भवन्ति। अत्र तव पदं मध्ये अस्ति। अस्य अन्वयः सूरयः इत्यनेनापि एवं च अखिल लोकमल क्षपन कथा मृताब्धि पदेनापि अन्वयः काकाक्षी गोलकन्यायेन कर्तुं शक्यते। तवैव कथा श्रुत्वा और तव एव यः सूरयः सूरयः ये तवैव जाताः तव एव ये सन्ति त्वामेव ये परमात्मानं मन्यन्ते ते एवं अस्य पद्यस्य पूर्वार्धं यद् वर्तते तत्र पूर्वार्धे इदं वाक्यं जातम् इति अस्मात् कारणात् वेदानां त्वयि एव तात्पर्यात् मंत्रदृष्टीनां ऋषीणां त्वयि एव तात्पर्यात् हे त्र्यधिपते हे त्रिगुणात्मिकायाः मायायाः स्वामिन् इति अस्मात् कारणात् त्वयि एव वेदस्य तात्पर्यात् वेदस्य त्वयि एव वचनव्यापारात् त्वयि एव पर्यवसानात् मंत्रदृष्टीनामपि त्वयि एव मनसः व्यापारात् सूरयः अखिल लोकमलक्षपन कथामृताब्धिम् अवगाह्य तपांसि त्रिविधानि दुःखानि जहुः। एवं अद्य अस्य पद्यस्य पूर्वार्धस्य यः वाक्यार्थः वर्तते तात्पर्यार्थः वर्तते स यथामति अत्र अद्य उक्तः। पुनः अग्रिमे दिने उत्तरार्धस्य विषये वक्ष्यते। ओम शान्तिः शान्तिः शान्तिः।